सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। नारदः कदाचित् भूलोकम् आगतः। तीर्थक्षेत्राणि पश्यन् सः किञ्चन मन्दिरं प्रति गच्छन् आसीत्। आतपाधिक्यकारणतः रथेन गच्छन् आसीत् सः। तदवसरे कश्चन निर्धनः अभिमुखम् आगतः। सः मूढमतिः अपि। नारदः कञ्चित् धनिकं मन्यमानः सः हस्तसङ्केतेन रथस्य स्थगनं कारयित्वा दैन्येन अवदत्, महोदय, महान् आतपः, भवान् तु यानेन गच्छति, अहं पादाभ्यां गच्छामि, सन्तप्ता भूमिः मम पादौ दहति, अतः भवदीया पादरक्षा यदि मह्यं दीयेत तर्हि महान् अनुग्रहः कृतः स्यात् इति। नारदः मृदुहृदयः। सः तस्य निर्धनस्य प्रार्थनाम् अङ्गीकृत्य पादरक्षां तस्मै दत्तवान्। अहो, भवान् तु भगवान् एव इति प्रशंसावचनानि वदन् सः निर्धनः पादरक्षां स्वीकृतवान्। क्षणं विरम्य सः अवदत्, आर्य, भवान् तु रथेन गच्छति, भवत्समीपे छत्रम् अस्ति, अहं तु पादाभ्यां गच्छामि। यस्य छत्रस्य उपयोगः भवता क्रियमाणः नास्ति तच्छत्रं यदि भवान् मह्यं दद्यात् तर्हि अहम् उपकृतः स्याम् इति। नारदः तस्य मुखम् आश्चर्येण पश्यन् तस्मै छत्रमपि दत्तवान्। यत् पृष्टं तद् ददाति एषः, एतत् समीपे अपारम् ऐश्वर्यमेव स्यात् इति विचिन्त्य सः निर्धनः पुनः अवदत्, मान्या, भवतः गृहे एतादृशाः रथाः बहवः स्युः, अतः एषः रथः मह्यं दीयताम्, तेन अहमपि सुखेन सञ्चारं कर्तुं शक्नुयाम् इति। एतस्य श्रवणात् नारदः क्रुद्धः। सः कोपमिश्रितेन स्वरेण, भोः, यस्य आवश्यकता आसीत् तद् भवता यदा पृष्टं तदा तत् सन्तोषेण दत्तं मया, किन्तु इदानीं भवान् यत् अनिवार्यं नास्ति तदपि पृच्छति। एतत् दुराशायाः लक्षणम्। दुराशाग्रस्तः भवान् दानस्वीकारयोग्यः नास्ति, अतः मया यद्यद् दत्तं तत्सर्वं भवत्सकाशात् विलुप्तं भवतु इति शापं दत्त्वा ततः अदृश्यताम् अगच्छत्। क्षणाभ्यन्तरे एव निर्धनसमीपे स्थितं पादरक्षा छत्रादिकम् अदृश्यं जातम्। सः निर्धनः शून्ये निहितदृष्टिः सन् स्वस्य दुराशाग्रस्ततां निन्दितवान्।